सुकृतं नामानि नामानि सुकृतं मामा सुकृतं नामानि नामानि सुकृतं मा सुकृतमिति सुकृतं मा देवेषु देवेषु मामा देवेषु ब्रूता ब्रूता देवेषु मामा देवेषु ब्रूता देवेषु ब्रूता ब्रूता देवेषु देवेषु ब्रूता दिनि ब्रूता देवेषु देवेषु ब्रूता दिनि ब्रूता दिनि ब्रूता ब्रूता दिनि देवेभ्यो देवेभ्यो इति ब्रूता ब्रूता दिनि देवेभ्यः इति देवेभ्यो देवेभ्यो इति देवेभ्य एवैव देवेभ्य इति देवेभ्य एव देवेभ्य एवैव देवेभ्यो देवेभ्य एवैनमेव देवेभ्यो देवेभ्य एवैनमेनमेवैनमेवैनमेवैनमेव एनमावेदेवेदेच्चावेदेति शतन्येव सरदो वर्धमानेच्च पिनगमो भवति शतमिति शतं दीर्घमायुर्मरदेनावर्धयन्ति शतमेनमेव सदात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः शतमानमिति शतमानं भवति शतायुः दीर्घमायुः आशास्तेयं यजमानोऽसौ आयुधाशास्ते सुप्रजास्तवाशास्ते सजातवनस्यावाशास्ते उत्तरां देवयज्ञावाशास्ते भूयोः विष्करणवाशास्ते दिव्यन्धावाशास्ते विश्वम्भयवाशास्ते इदनेन हविषाशास्ते तदस्यात्तदुध्या तदस्मै देवारासन्तां तदग्निर्देवो देवेभ्यो वरते वयमग्नेर्मानुषाः इष्टं च वेदं च उभे च नोद्या वा पृथिवी अकुम्भसस्मादां इह गतिर्वामस्वेदं च नमो देवेभ्यः शतमानं भवति शतायुः पुरुषः शतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति पर्याप्त्यानन्तरायाय सर्वस्तमोदिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य नित्यै सर्वमेव तेनाप्नोति सर्वं जयति यजमानस्य अखण्डमेधा प्रज्ञायसो विद्येर्बलाभिवृद्धिद्वारा अखण्डैश्वर्याभिवृद्धिरस्तु धर्मकार्याचरणसिद्धि